श्री श्री ब्रह्म संहिता की जय। ईश्वरा परमा कृष्णा सच्चिदानंद विग्रह अनादिरादिर्गोविंद सर्वकारण कारणम् चिंतामणि प्रकर सद्म सुकल्प वृक्ष लक्षावृतेषु सुरभिरभिपालयन्तम् लक्ष्मी सहस्रशत संभ्रम सेव्यमानम् गोविन्दमादिपुरुषं तमहं भजामि। वेणुकुनन्तमरविन्ददलायताक्षं बर्हावतं समचिताम्बुदसुन्दराङ्गं कन्दर्पकोटिकमनीयविशेषशोभं गोविन्दमादिपुरुषं तमहं भजामि। आलोलचन्द्रकलशध्वनमाल्यवंशी रत्नाङ्गदं प्रणयकेलिकलाविलासं श्यामं त्रिभङ्गललितं नियतप्रकाशं गोविन्दमादिपुरुषं तमहं भजामि। अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यान्ति पान्ति कलयान्ति चिरं जगन्ति आनन्दचिन्मयसदुज्ज्वलविग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि। अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तो गोविन्दमादिपुरुषं तमहं भजामि। पन्तास्तु कोटिशतवत्सरसम्प्रगम्य वायोरधापि मनसो मुनिपुङ्गवानां सोऽप्यस्ति यत्प्रपदसिम्यविचिन्ततत्त्वे गोविन्दमादिपुरुषं तमहं भजामि। यद्भावभावितद्विजो मनुजास्तदैव सम्प्राप्य रूपमहिमा सनयानभूषा सुक्तैर्यमेव निगमा प्रदितैस्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि। आनन्दचिन्मयरसा प्रतिभाविताभिः ताभिर्यजेव निजरूपतया कलाभिः गोलोकयेव निवसत्यखिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि। प्रेमाञ्जनच्चुरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यं स्यम्भुतामपि तदा समुपैति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि। रामादिमूर्तिषु कलानियमेन तिष्ठान् नानावतारमकरोद्भुवनेषु किन्तु कृष्णा स्वयं समभवत्परमाप्पुमान्यो गोविन्दमादिपुरुषं तमहं भजामि। यस्या प्रभा प्रभवतो जगदण्डकोटि कोटिस्वशेषवसुधादिविभूतिभिन्नं तद्ब्रह्मनिष्कलमनन्तमशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि। आनन्दचिन्मयरसात्मतया मनस्सु यप्राणिनन् प्रतिफलं स्मरतामुपेत्य लीलायितेन भुवनानि जयन्तजस्रं गोविन्दमादिपुरुषं तमहं भजामि। माया हि यस्य जगदण्डशतानि सूते त्रैगुण्यतद्विषयभेदवितायमाना सत्त्वावलम्बि परसत्त्वविशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि। एकोपचौरशयितुं जगदण्डकोटिं यच्छक्तिरस्ति जगदण्डचयाय दन्ता अण्डान्तरस्थपरमाणुचयन्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि। गोलोकनाम्नि निजदाम्नि तलेश तस्या देवी महेश हरिदामसुतेषु तेषु ते ते प्रभावनिचाय विहिताच्चयेन
गोविन्दमादिपुरुषं तमहं भजामि सृष्टिस्थितिप्रलयसाधनशक्तिरेका चायैव यस्य भुवनानि विवर्ति दुर्गा इच्छानुरूपमपि यस्य सचेष्टते सा गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यदा दधिविकारविशेषयोगात् सञ्जायते न हि तथा पृथगस्ति हेतो यं शम्भुतामपि तदा समुपैति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि दीपाच्चिरेव हि दशान्तरमभ्युपेत्य दीपायते विवृतहेतुसमानधर्मा यस्तादृगेव च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि यं कारणर्णवजले भजति स्म योगा निद्रामनन्तजगदण्डशरोमकूपा आधारशक्तिमवलम्ब्य परं स्वमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि यस्वैकनिश्वसितकालमदावलम्ब्य जीवन्ति लोमविलजा जगदण्डनादा विष्णुर्महंसः यस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि भास्वान् यदा स्म सकलेषु निजेषु तेजा स्वीयं कियत् प्रकटयत्यभिदद्वदत्र ब्रह्मायये च जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं विनिधाय कुम्भा द्वन्द्वे प्रणामसमयेश गणाधिराजा विघ्नं विहन्तुमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्निर्मही गगनमम्बुमरुद्दिचच्चा कालास्तदात्ममनसीति जगत्त्रयानि यस्मद्भवन्ति विभवन्ति विचन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि यच्चक्षुरेश सविता सकलाग्रहाणां राजा समस्तसुरमूर्तिरशेष तेजा यस्यग्नय भ्रमति संवृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि धर्मोदपापनिचयाश्रुतयास्तपांसि ब्रह्मादिकीटपतगावदयच्च जीवा यद्दत्र मात्र विभवा प्रकटप्रभावा गोविन्दमादिपुरुषं तमहं भजामि यस्वीन्द्रगोपमधवेन्द्रमहोस्वकर्मा बन्धानुरूपबलभाजनमातनोति कर्माणि निर्दहति किन्तु च भक्तिभाजां गोविन्दमादिपुरुषं तमहं भजामि श्रिया कान्ता कान्ता परमपुरुषा कल्पतरव द्रुमा भूमि चिन्तामणि गणमयी तोयममृतं कदा गानं नाट्यं गमनमपि वंसि प्रियसखी चिदानन्दं ज्योते परमपि तदस्वद्यमपि च स यत्र क्षीराब्धिस्रवति सुरभिभ्यश्च सुमहान् निमेषार्धक्यो व्रजाति न हि यत्रापि समयः भजय श्वेतदीपं तमहामिह गोलोकमिति यम् इदान्तस्ते सन्तक्षिति विरालचारः कतिपये हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। जय श्री श्री चैतन्य शिष्टाष्टकम की जय। जगद्गुरु शील प्रभुपाद की जय। निताय गौर प्रेमानंदे। हरि हरि बोल।